अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासऋषिः अनुष्टुप्छन्दः त्रयम्बकरुद्रो देवता ह्रां बीजं श्रीं शक्तिः ह्रीं केलकं मम मनसोऽभीष्टसिद्धर्दे जपे विनियोगः ह्रामिच्छादिषड्बीजैः षडङ्गन्यासः ध्यानम् शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयधं दक्षभागे वहन्तं नागं पासञ्च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि दूर्वास उवाच प्रणम्यसिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं, देवं, देवं रक्षार्धं निर्मितं पुरा रुद्रो मे चाग्रतः पातु पातु पार्श्व हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदाशिवः वागीसः पातु मे जिह्वां ओष्टौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवं बाहुंश्चैवापि नाकदृत् हृदयं मे महादेवः ईश्वरो व्यास्तनान्तरं नाभिं च वक्षश्च पातु सर्वं गुमापतिः बाहुमज्जान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वरं रक्षतु सर्वेशो गात्राणि च यथाक्रमम् वज्रशक्तिधरं चैव कुसधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्धायं राजभवसे विरूपाक्षस्तु पातु मां शीतोष्णातदःकालेषु दुहिनाध्रुमकण्टके निर्मनुष्ये मार्गे त्राहि मां वृषभध्वज इच्चेतद्रुद्रकवचं पवित्रं पावनाशनं महादेवप्रसादेन दूर्वा ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम् विज्यार्दि लभते विज्ञां धनार्दि लभते धनं कन्याद्धि लभते कन्यं नभयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्दि मोक्षमाप्नुयात् त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनादा त्राहि मां त्रिपुरन्तक पासं खड्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवे स त्राहि मां जगदीश्वर शत्रुमज्जे सभामज्जे ग्राममज्जे गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सल त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणामनसा चैव त्वं बुद्धिश्च यथा सदा జ్వర జ్వరయం చింది జ్వరం చింది గ్రహభయం చింది సర్వత్రున్ నివాత్యావ్యాధి నివం రుద్రలోకం సుద్రలోకం సగచ్చతోన్నమా స్కందూర్వాస ప్రోక్ శ్రీరుద్రకచం ఓం నమ శివాయ अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासऋषिः अनुष्टुप्छन्दः त्रयं वकरुद्रो देवता ह्रां बीजं श्रीं शक्तिः ह्रीं केलकं मम मनसोऽभीष्टसि जपे विनियोगः षड्बीजैः षडङ्गन्यासः ध्यानम् शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयधं नागं वहन्तं नागं पासञ्च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि दूर्वास उवाच प्रणम्यसिरसा देवं स्वयंभुं भुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं, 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 देवं।, देवं रक्षार्धं निर्मितं पुरा रुद्रो मे चाद्रतः पातु पातु, पातु पार्श्वो हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदाशिवः वागीसः पातु मे जिह्वां ओष्टौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवं बाहुं सैवापि हृदयं मे महादेवः ईश्वरो व्यास्तनान्तरं नाभिङ्कटिं च वक्षश्च पातु सर्वं गुमापतिः बाहुमज्जान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वरं रक्षतु सर्वेसो गात्राणि च यथाक्रमं वज्रशक्तिधरं चैव पासाङ्कुशधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्धायं राजभवसे विरूपाक्षस्तु पातु मां शीतोष्णातदःकालेषु दुहिना ध्रुमकण्टके निर्मनुष्येषमार्गे त्राहि मां वृषभध्वज इच्छेतद् पवित्रं पावनाशनं महादेवप्रसादेन दूर्वा सोमुनिकल्पितं ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्दि लभते विद्यां धनार्दि लभते कन्यादि लभते कन्यां नभयं विन्दते क्वचित् अपुत्रो लभते पुत्रं त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनादा त्राहि मां त्रिपुरन्तका पासं खड्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवे स त्राहि मां जगदीश्वर शत्रुमज्जे सभामज्जे ग्राममज्जे गृहान्तरे गमानागमने चैव त्राहि मां भक्तवत्सल त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणा मनसा चैव त्वं बुद्धिश्च यथा सदा జ్వర భయం సర్వ చివ జ్వరం చింది గ్రహభయం చింది సర్వత్రున్ నివాత్యావ్యాధి నివం రుద్రలోకం స రుద్రలోకం సగచ్చ తోన్నమా స్కందూర్వాస ప్రోక్ శ్రీరుద్రకచం ఓం నమ శివాయ अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासऋषिः अनुष्टुप्छन्दः त्रयं वकरुद्रो देवता ह्रां बीजं श्रीं शक्तिः ह्रीं केलकं मम मनसोऽभीष्टसिद्धर्दे के विनियोगः षडङ्गन्यासः ध्यानम् शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयधं दक्षभागे वहन्तं नागं पासञ्च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि दूर्वास उवाच प्रणम्यसिरसा देवं स्वयंभुं भुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं, देवं, अहो देवं रक्षार्धं निर्मितं पुरा रुद्रो मे चाद्रतः पातु पातु, पातु पार्श्वो हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदाशिवः वागीसः पातु मे जिह्वां ओष्टौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहुं सैवापि हृदयं मे महादेवः ईश्वरो व्यास्तनान्तरं नाभिङ्कटिं च वक्षश्च पातु सर्वं उमापतिः बाहुमज्जान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वरं रक्षतु सर्वेशो गात्राणि च यथाक्रमं वज्रशक्तिधरं चैव पासाङ्कुशधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायं राजभवसे विरूपाक्षस्तु पातु मां शीतोष्णातदःकालेषु दुहिना ध्रुमकण्टके निर्मनुष्येषमार्गे त्राहि मां वृषभध्वज इच्छेतद्रुद्रकवचं पवित्रं पावनाशनं महादेवप्रसादेन दूर्वा सोमुनिकल्पितं ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्दि विद्यां धनार्दि लभते धनम् कन्याद्धि लभते कन्यां नभयं विन्दते क्वचित् अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात् त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनादा त्राहि मां त्रिपुरन्तका पासं खड्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवे स त्राहि मां जगदीश्वर शत्रुमजे सभामज्जे ग्राममज्जे गृहान्तरे गमानागमने चैव त्राहि मां भक्तवत्सल त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणामनसा चैव त्वं बुद्धिश्च यथा सदा ज्वरभयं चिन्दी सर्वज्वरभयं चिन्दी ग्रहभयं चिन्दी सर्वशत्रुन्निवात्यापि सर्वव्याधिनिवारणं रुद्रलोकं स गच्छति रुद्रलोकं स गच्छ गच्छतोन्नमा इति स्कन्दपुराणे दूर्वासप्रोक्तं श्रीरुद्रकवचम् ॐ नमः शिवाय अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दूर्वासऋषिः अनुष्टुप्छन्दः त्रयं वकरुद्रो देवता ह्रां बीजं श्रीं शक्तिः ह्रीं केलकं मम मनसोऽभीष्टसिद्धर्दे जपे विनियोगः ह्रामिच्छादिषड्बीजैः षडङ्गन्यासः ध्यानम् शान्तं पद्मासनस्थं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयधं दक्षभागे वहन्तं नागं पासञ्च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि दूर्वास उवाच प्रणम्यसिरसा देवं स्वयंभुं भुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं रुद्रवर्म प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्धं निर्मितं पुरा रुद्रो मे चाद्रतः पातु पातु पार्श्व हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः नेत्रयोस्त्र्यम्बकः पातु मुखं पातु महेश्वरः कर्णयोः पातु मे शम्भुः नासिकायां सदाशिवः वागीसः पातु मे जिह्वां ओष्टौ पात्वम्बिकापतिः श्रीकण्ठः पातु मे ग्रीवां बाहुं सैवापि हृदयं मे महादेवः ईश्वरो व्यास्तनान्तरं नाभिङ्कटिं च वक्षश्च पातु सर्वं वुमापतिः बाहुमज्जान्तरं चैव सूक्ष्मरूपः सदाशिवः स्वरं रक्षतु सर्वेसो गात्राणि च यथाक्रमं वज्रशक्तिधरं चैव पासाङ्कुशधरं तथा गण्डशूलधरं नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्धायं राजभवसे विरूपाक्षस्तु पातु मां शीतोष्णातदःकालेषु दुहिना ध्रुमकण्टके निर्मनुष्येसमे मार्गे त्राहि मां वृषभध्वज इच्छेतद् पवित्रं पावनाशनं महादेवप्रसादेन दूर्वा सोमुनिकल्पितं ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं विद्यार्दि विद्यां धनार्दि लभते कन्यादि लभते कन्यां नभयं विन्दते क्वचित् अपुत्रो लभते पुत्रं त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनादा त्राहि मां त्रिपुरन्तका पासं खड्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च नमस्करोमि देवे स त्राहि मां जगदीश्वर शत्रुमज्जे सभामज्जे ग्राममज्जे गृहान्तरे गमानागमने चैव त्राहि मां भक्तवत्सल त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायणं कर्मणामनसा चैव त्वं बुद्धिश्च यथा सदा ज्वरभयं चिन्दी सर्वज्वरभयं चिन्दी ग्रहभयं चिन्दी सर्वशत्रुनिवात्यापि सर्वव्याधिनिवारणं रुद्रलोकं स गच्छति रुद्रलोकं स गच्छ गच्छतोन्नमा इति स्कन्दपुराणे दूर्वासप्रोक्तं श्रीरुद्रकवचम् ॐ नमः शिवाय